ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿ ಪರಿಭಾವ್ಯ ಚ ಇದಾनीम् ಅಗ್ರೆ ಸೂತ್ರಂ ವರ್ತತೆ ನವೇತಿ ವಿಭಾಷಾ. ನವೇತಿ ವಿಭಾಷಾ ನ ವಾ ಇತಿ ವಿಭಾಷಾ ಇತಿ ಚತುಷ್ಪದಾತ್ಮಕಂ ಸೂತ್ರಂ ವರ್ತತೆ. ಇದಂ ಚತುಷ್ಪದಾತ್ಮಕಂ ಸೂತ್ರಂ. ಸೂತ್ರಸ್ಯ ಅಯಮರ್ಥಃ ನಿಷೇಧ ವಿಕಲ್ಪಯೋಃ ವಿಭಾಷಾ ಸಂಜ್ಞಾ ಸ್ಯಾತ್ ಇತಿ. ನ ಇತ್ಯಸ್ಯ ನಿಷೇಧಃ ಇತ್ಯರ್ಥಃ, ವಾ ಇತ್ಯಸ್ಯ ವಿಕಲ್ಪಃ ಇತ್ಯರ್ಥಃ. ತಥಾ ಚ मिलित्वा सूत्रार्थः एवं सम्पद्यते निषेध विकल्पयोः विभाषा संज्ञा स्यात् इति भवतु. अनन्तरं सूत्रं वर्तते स्वं रूपं शब्दस्य अशब्दसंज्ञा इति. स्वं रूपं शब्दस्य अशब्दसंज्ञा. अत्र शब्दस्य स्वं रूपं संज्ञी. शब्द अशब्द संज्ञा इत्यस्य स्वं रूपं शब्दस्य संज्ञी इति बोध्यं. स्वं रूपं शब्दस्य अशब्द संज्ञा इति तु शब्दशास्त्रे या संज्ञा तां विना इति व्याख्यानं कर्तव्यम्. किमर्थमिदं सूत्रम् आरब्धम् इति चेत्, यदि इदं सूत्रं न स्यात् तर्हि किं स्यात्? इदानीम् अग्नेर्ढक् इति किञ्चित् सूत्रं वर्तते. अग्नेर्ढक् इत्यस्य अग्निशब्दात् ढक् प्रत्ययः भवति इत्यर्थः. तत्र अग्नेर्ढक् इति यदि वयं वदामः, सूत्रं वदामः, तर्हि किं स्यात्? तर्हि तत्र अग्नेर्ढक् इति यदि ढक् प्रत्ययस्य विधानं कुर्मः, तदा अग्निवाच्य अंगारस्यापि ढक् प्रत्ययः स्यादित्यापत्तिः. अग्निवाच्य अंगारकः, अंगारकं जानन्ति खलु? कन्नडभाषायां केण्ड इति वदामः. अंगारकं अंगारकं जानन्ति? तथा च अंगारकस्यापि तत्र ढक् प्रत्ययः. कुतः? अग्नेः ढक् इत्युक्तवन्तः. अग्निशब्दस्य इति नोक्तवन्तः खलु. अग्नेः ढक् नाम अग्निशब्दवाच्य अंगारस्यापि ढक् प्रत्ययः स्यात् इत्यापत्तिः भवति. तादृश आपत्तिनिवारणार्थम् अत्र किमुक्तम्? अत्र शब्दस्य स्वं रूपं संज्ञि इति. शब्दस्य स्वं रूपं, शब्दस्य तत्स्वरूपम् एव संज्ञी भवति. शब्दस्य स्वं रूपं संज्ञी भवति. अर्थात् एवमेव अपरः अपि आक्षेपः वर्तते. अग्निशब्दस्य ढक् प्रत्ययः भवति इत्युक्ते अग्निशब्दपर्यायशब्दानामपि स्यात् इति. वह्नि इत्यर्थी, अनल इत्यर्थी इत्यस्ति. एवञ्च वह्निशब्दस्य एवं अनलशब्दस्य अन्येषामपि शब्दानां पर्यायवाचकशब्दानामपि ढक् प्रत्ययः स्यात् इत्यापत्तिः स्यात्. तन्माभूदिति अत्र स्वं शब्दस्य स्वं रूपं संज्ञी इति उक्तम्. अर्थात् अज्ञादिशब्दस्य यत् स्वरूपं श्रुतं तदेव अज्ञादिशब्दैः प्रत्येतव्यम् इत्यर्थः. न तु तदन्यः. अर्थात् अग्निवाच्य अंगारादिकम् अथवा तत्तत् पर्यायशब्दो वा न ग्राह्यः इत्यर्थः. तथा च अग्नेः ढक् इत्युक्ते अग्नि इति शब्दादेव, अर्थात् अग्नि इति प्रातिपदिकादेव किं भवति? ढक् प्रत्ययः भवति. न तु तत्पर्यायवाचकशब्दानाम् अथवा तद्वाच्य अंगारकादीनां भवतु इति आक्षेपः नास्ति. अतः इदं सूत्रम् आवश्यकम्.
भवतु नाम तर्हि शब्दस्य स्वं रूपं संज्ञि इति बोध्यं भवतु, परन्तु अयं नियमः आद्गुणः एवं वृद्धिः इत्यादौ नास्ति नियमः। कुतः? तत्र आद्गुणः इत्युक्ते गुणः नाम शब्दस्य स्वं रूपं संज्ञि इत्युक्तवन्तः। गुणः अर्थात् अवर्णात् अचिपरे गुणः स्यात् इत्यस्य गुण इति शब्द एव आदेशः स्यात्। कुतः? गुणः इत्युक्ते तत्र किं भवति? शब्दस्य स्वं रूपं संज्ञि। स्वं रूपं संज्ञि इत्युक्ते स्वं रूपं नाम किं? गुण इति शब्दस्वरूपं तदेव संज्ञि भवति। तथा च अवर्णात् अचिपरे गुणः स्यात् इत्युक्ते गुण इति शब्दः एव आदेशः स्यात् इति चेत् तत्र वक्ति शब्दशास्त्रे या संज्ञा तां विना इति। शब्दशास्त्रे यदि संज्ञा भवति चेत् तां विना, अर्थात् अत्र तत्र तदर्थग्रहणं कर्तव्यम् इत्यर्थः। तदर्थग्रहणम् अर्थात् वृद्धिः गुणः इति यत्र विधानं क्रियते तत्र तु गुणः इत्युक्ते गुणः इति शब्दस्वरूपस्य संज्ञा न भवति, अपि तु गुणवाचक अकारस्य एवं एकारस्य ओकारस्य च संज्ञा भवति इत्यर्थः। तथा च शब्दशास्त्रे इयं संज्ञा वर्तते, गुणः इति संज्ञा वर्तते। अतः शब्दशास्त्रे या संज्ञा तां विना इत्युक्ते गुणः इति यदि वदामः तर्हि तदर्थस्य ग्रहणं। गुणशब्दवाच्यं किं वर्तते? वाच्यः अकारः एवं एकारः ओकारः, तस्य ग्रहणं कर्तव्यं, न तु शब्दस्वरूपस्य ग्रहणम् इत्यभिप्रायः। अवगतं खलु? इदानीं प्रकृते एव प्रश्नः भवति। इदानीं भोः एवं चेत् तर्हि नवेति विभाषा इत्यस्ति सूत्रं। नवेति विभाषा इति पूर्वसूत्रे तावत् न वा इति विभाषा इत्यस्ति। तत्र न इत्यस्य निषेधः अर्थः, वा इत्यस्य विकल्पः अर्थः इति कृत्वा निषेधविकल्पयोः विभाषा संज्ञा इत्युक्तवन्तः। परन्तु शब्दस्य स्वं रूपं संज्ञि इति उत्तरत्र व्याख्यानं कृतं वर्तते। तथा च न वा इति विभाषा इत्युक्ते न वा शब्दयोः एव विभाषा संज्ञा स्यात्। कुतः? शब्दस्य स्वं रूपं संज्ञि। शब्दस्य स्वं रूपं संज्ञि इत्युक्तत्वात् तथा च न वा इति शब्दयोः एव तत्र किं स्यात्? एतादृश संज्ञा स्यात् इत्यापत्तिः। अतः कथं तत्र निषेधविकल्पयोः इति न शब्दार्थस्य वा शब्दार्थस्य ग्रहणं कर्तुं शक्यते इति चेत् सत्यं भोः सत्यम्। अथापि अत्र न वा इति विभाषा इत्यत्र इति शब्दः वर्तते। इति शब्दस्य अवसरः एव नास्ति। कुतः? न इत्यस्य निषेधः अर्थः, वा इत्यस्य विकल्पः अर्थः चेत् तर्हि इति शब्दस्य को अर्थः? यः कोऽपि अर्थः एव नास्ति। तथा च तस्य ग्रहणं व्यर्थं स्यात्। परन्तु इति शब्दग्रहणसामर्थ्यात् अत्र न वा इति शब्दयोः न विभाषा संज्ञा, किन्तु न इति शब्दवाच्य अर्थस्य वा शब्दवाच्य अर्थस्य ग्रहणं कर्तव्यं भवति। तत् कथम् इति चेत् अत्र इति शब्दः वर्तते खलु, सः इति शब्दः काकाक्षिन्यायेन उभाभ्याम् अर्थात् न वा शब्दाभ्यां सम्बध्यते। उभाभ्यां सम्बध्यते, न वा शब्दाभ्यां सम्बध्यते काकाक्षिन्यायेन। काकाक्षिन्यायं नाम काकाक्षिन्यायः जानन्ति वा तन्न्यायं? काकाक्षिः नाम काकः जानन्ति, काकं जानन्ति खलु भवन्तः? काकस्य अक्षिद्वयं नास्ति। अक्षिद्वयम्, अक्षि नाम चक्षुः, चक्षुर्द्वयं नास्ति तस्य, एकमेव चक्षुः वर्तते तस्य।
एकमेव चक्षुः परन्तु स एक एव चक्षुः किं करोति वामभागे अपि स एव चक्षुः आगच्छति दक्षिणभागे अपि स एव चक्षुः आगच्छति जानन्ति वा अवगतं वा तथा च तस्य काकस्य एकमेव चक्षुः वर्तते स एकमेव चक्षुः वामभागेपि आगच्छति दक्षिणभागेपि आगच्छति परन्तु चक्षुद्वयं नास्ति तथा च एकमेव चक्षुः वामभागे अपि आगच्छति एवं दक्षिणभागेपि एवमेव इति शब्दः काकाक्षिन्यायेन न इति शब्देनापि सम्बन्धं प्राप्नोति वा इति शब्देनापि सम्बन्धं प्राप्नोति अवगतं वा तथा च नेति वेति विभाषा इति न इति वा इति विभाषा इति भवति इदानीं न इति इत्युक्तत्वात् इति शब्दसामर्थ्यात् इति शब्दः अत्र उक्तं वर्तते इति शब्दः तथा च इति शब्दसामर्थ्यात् किं भवति तत्र सः इति शब्दः पदार्थविपर्यासकृत् अर्थात् वैपरीत्यवाची वर्तते वैपरीत्यवाची नाम यत्र यत्र इति शब्दस्य ग्रहणं कुर्मः तदा किं सः इति शब्दः किं करोति तदर्थस्य वाचकः भवति तदर्थस्य द्योतकः भवति तत् कथम् इति चेत् कश्चन नियमः वर्तते अस्माकं कश्चन नियमः किमिति कः नियमः इति चेत् शब्दशास्त्रे इति शब्दग्रहणे अर्थो ग्राह्यः अर्थशास्त्रे इति शब्दग्रहणे शब्दो ग्राह्यः इत्यस्ति नियमः अर्थशास्त्रे अर्थशास्त्रं नाम अस्माकं भाषा व्यवहारः अर्थशास्त्रं भवति तत्र इति शब्दग्रहणे किं भवति शब्दग्रहणं भवति उदाहरणार्थम् इदानीं घटः इति मा उच्चार घटः इति उच्चारय इति वदामः घटः इति उच्यताम् इति घटः इति उच्यताम् इति यदि वदामः तर्हि किं करोति घटः इति उच्यताम् इत्युक्ते घटरूपपदार्थं वदति वा सः न वदति अपि तु घटः इति शब्दमेव वदति सः तथा च अर्थशास्त्रे इति शब्दग्रहणे शब्द एव ग्राह्यः भवति तथा च घटः इति उच्यताम् इत्युक्ते घटः इति शब्दमेव वदति तथा च इति शब्दग्रहणात् अर्थशास्त्रे किं भवति तत्र अर्थशास्त्रे तावत् किं भवति शब्दस्य ग्रहणं भवति परन्तु व्याकरणशास्त्रे अत्रैव उदाहरणं नवा इति विभाषा नेति वेति विभाषा इत्युक्ते अत्र न इति इत्युक्तत्वात् शब्दशास्त्रे इति शब्दग्रहणे अर्थो ग्राह्यः इत्यस्ति नियमः तथा च शब्दशास्त्रे अर्थात् व्याकरणशास्त्रे इति शब्दग्रहणे अर्थः गृह्यते तथा च किं भवति न इति इत्युक्ते निषेधः इत्यर्थः वा इति इत्युक्ते विकल्पः इत्यर्थः स्वीक्रियते तथा च तदेव वैपरीत्यवाची इति शब्दग्रहणात् अयं विशेषः अर्थः लभ्यते तथा च सूत्रार्थः एवं सम्पद्यते नवा इति विभाषा इत्युक्ते निषेध विकल्पयोः विभाषा संज्ञा स्यात् इत्यर्थः सम्पद्यते इदानीं भवतु एतादृश अर्थः इदानीं अस्माकं ज्ञातः परन्तु अत्र विभाषा इत्युक्तम् अर्थात् विभाषा यद्यपि विभाषा शब्दः सर्वत्र अर्थात् वैदिकादिप्रक्रिये याज्ञिकप्रक्रिये तावत् याज्ञिकप्रयोगादिषु विभाषा शब्दः केवलं विकल्पे अर्थे दृष्टः विकल्पे अर्थे कुतः मेध्यः पशुरनड्वान् विभाषितः इत्यस्ति वाक्यं मेध्यः पशुरनड्वान् विभाषितः अर्थात्
यागे तावत् पशुहिंसा कर्तुमपि शक्यते अकर्तुमपि शक्यते इति। विभाषा नाम तत्र करोतु वा न करोतु, तत्र याज्ञिकप्रयोगे तावत् नास्ति दोषः इति वदति। मेध्यः पशुर्नड्वान् विभाषितः, तत्र विभाषाशब्दः विकल्पार्थे दृष्टः वर्तते। परन्तु इह तु शास्त्रे अर्थात् व्याकरणशास्त्रे निषेधविकल्पयोः विभाषासंज्ञा भवति। निषेधविकल्पयोः विभाषासंज्ञा तथा च निषेधविकल्पयोः विभाषासंज्ञा कुतः इत्युक्ते तत्र उत्तरत्र स्पष्टीभविष्यति, अग्रे स्पष्टीभविष्यति। तत्र भवतु नाम इदानीम् अत्र विभाषा इत्युक्तं वर्तते। तत्र विभाषा तावत् त्रिविधा विभाषा वर्तते। त्रिविधा विभाषा व्याकरणशास्त्रे। का सा विभाषा इत्युक्ते प्राप्तविभाषा, अप्राप्तविभाषा, प्राप्ताप्राप्तविभाषा इति विभाषा त्रिविधा वर्तते। तदेव प्राप्ताप्राप्तविभाषा इत्यस्याः उभयत्र विभाषा इति नामान्तरमपि विद्यते। तत्तु अनन्तरं पश्यामः। प्रथमतः प्राप्तविभाषा इत्यस्ति। प्राप्तविभाषा इत्यस्य उदाहरणं भवति वर्णाश्रमेतरे वर्णाश्रमेतराः इति। वर्णाश्रमेतरे वर्णाश्रमेतराः इति। अत्र द्वन्द्वसमासः क्रियते। वर्णश्च आश्रमश्च इतरश्च वर्णाश्रमेतर इत्यस्ति। तत्र बहुवचनं भवति। यदा वर्णाश्रम इतर इति शब्दस्य द्वन्द्वसमासं कुर्मः, यद्यपि इतर इति शब्दः यद्वर्तते, यः शब्दः वर्तते, स शब्दः सर्वादिगणे पठितः वर्तते। इतरशब्दः सर्वादिगणे पठितः वर्तते। एवञ्च सर्वादीनि सर्वनामानि इति सूत्रेण तस्य सर्वनामसंज्ञा विद्यते इतरशब्दस्य। परन्तु द्वन्द्वे च इति सूत्रेण, द्वन्द्वे च इत्यस्ति किञ्चित् सूत्रं। द्वन्द्वे च इति सूत्रेण इतरशब्दस्य द्वन्द्वसमासः यदि क्रियते, द्वन्द्वसमासं यदि कुर्मः, तदा तस्य नित्यतया सर्वनामसंज्ञा निषेधः वर्तते इत्यर्थः। द्वन्द्वे च इति सूत्रे किं करोति? सर्वनामसंज्ञा न भवति। यदा द्वन्द्वसमासं यदि कुर्मः तदा इतरशब्दस्य सर्वनामसंज्ञा नास्ति इति निषेधः क्रियते। तथा च वर्णाश्रम इतर इति द्वन्द्वसमासे सति तत्र किं भवति? इतरशब्दस्य द्वन्द्वे च इति सूत्रेण सर्वनामसंज्ञा निषेधः प्राप्तः। सर्वनामसंज्ञा निषेधः प्राप्तः वर्तते। तत्र किं करोति? इदानीं विभाषा जसि इति सूत्रेण, विभाषा जसि इति सूत्रेण किं करोति? जस् प्रत्यये परे, यदि जस् इतरशब्दस्य यद्यपि नास्ति, परन्तु जस् प्रत्यये परे तु जस् प्रत्ययः यदि परे भवति तदा सर्वनामसंज्ञा विकल्पतया भवति, विकल्पेन आगच्छति इति वक्ति। तथा च इयं विभाषा अर्थात् विभाषा जसि इति सूत्रं किं करोति? यद्यपि तत्र द्वन्द्वे च इति सूत्रेण सर्वनामसंज्ञा निषेधः प्राप्तः, प्राप्तस्य प्राप्तायाः सर्वनामसंज्ञायाः अथवा प्राप्तस्य सर्वनामसंज्ञा निषेधस्य विभाषा जसि इति सूत्रं विभाषा करोति। अतः इदं सूत्रं प्राप्तविभाषा इत्यस्य उदाहरणं भवति इत्यर्थः। तथा च प्राप्तविभाषा अर्थात् निषेधस्य प्राप्ते सति विभाषां करोति।
विभाषां करोति नाम तत्र इतरशब्दस्य सर्वनामसंज्ञा भवति न भवति इत्यर्थः सम्पद्यते। तथा च सर्वनामसंज्ञायां सत्यां वर्णाश्रमेतरे इति इतरे इति रूपं भवति। यदा सर्वनामसंज्ञा न भवति तदा वर्णाश्रम इतराः इति रूपं भवति इत्यभिप्रायः। अवगतं वा? अनन्तरम् अप्राप्तविभाषा इत्यस्य उदाहरणम् अप्राप्तविभाषा इत्यस्ति। अप्राप्तविभाषा इत्यस्य उदाहरणं भवति तीयस्य ङित्सु विभाषा इति। तीयस्य ङित्सु वा इति वदति, तीयस्य ङित्सु विभाषा इति। यद्यपि अत्र द्वितीयस्मै द्वितीयाय इत्युदाहरणं, द्वितीयस्मै द्वितीयाय इति। यद्यपि तीय इति प्रत्ययः वर्तते, तीयप्रत्ययः, सः तीय इति प्रत्ययः सर्वादिगणे तस्य पाठः नास्ति, सर्वादिगणे नान्तर्भवति तीयप्रत्ययः। तथा च पाठ अभावात् तीयप्रत्ययान्तस्य, इदानीं द्वितीया इत्यस्ति, तीयप्रत्ययान्तस्य तत्र सर्वनामसंज्ञा नास्ति। तथा च तीयप्रत्ययान्तस्य अर्थात् द्वितीया इति शब्दस्य सर्वनामसंज्ञा अप्राप्ता वर्तते, सर्वनामसंज्ञा नास्ति, तथा च सर्वनामसंज्ञा अप्राप्ता वर्तते तत्र। तथा च सर्वनामसंज्ञायां विभाषा करोति इदं सूत्रम्, अर्थात् तीयस्य ङित्सु वा इति, तीयस्य ङित्सु विभाषा इति वार्तिकम्। तत्र किं करोति, तीयप्रत्ययान्तस्य यद्यपि सर्वनामसंज्ञा नास्ति अथापि ङित्सु, ङित्सु नाम ङकार इद्भूतप्रत्ययाः यदि परे भवन्ति चेत् इदानीं चतुर्थी विभक्तौ प्रत्ययः किं वर्तते, ङे इति प्रत्ययः भवति। चतुर्थी विभक्तौ ङे प्रत्ययः भवति। तस्य ङे इति प्रत्यये यदि परे भवति चेत् ङित्सु वा इति, ङित्सु विभाषा, अर्थात् तीयप्रत्ययान्तस्य ङित् प्रत्यये परे विभाषां करोति इदं सूत्रम्। तथा च अप्राप्तस्य सर्वनामसंज्ञाय, अप्राप्तसर्वनामसंज्ञायाः विभाषां करोति इदं सूत्रम् इति कृत्वा, इदं वार्तिकम् इति कृत्वा अप्राप्तविभाषायाः उदाहरणम् इदं भवति। तथा च यदा सर्वनामसंज्ञा भवति तदा द्वितीयस्मै इति, सर्वनाम्नः स्मै इति सूत्रेण स्मै प्रत्ययः भवति, सर्वनाम तत्र द्वितीयस्मै इति रूपं सिद्ध्यति। यदा सर्वनामसंज्ञा न भवति तदा रामाय इतिवत् द्वितीयाय इति रूपं सिद्ध्यति इत्यभिप्रायः। इदम् अप्राप्तविभाषायाः उदाहरणं भवति। भवतु नाम इदानीम् अन्यद्वर्तते, इदानीं प्राप्ताप्राप्तविभाषा इति। यद्यपि अस्य सूत्रस्य प्रयोजनं प्राप्तविभाषामध्ये वा अप्राप्तविभाषामध्ये वा नास्ति, अपि तु प्राप्ताप्राप्तविभाषा यत्र भवति तत्रैव अस्य सार्थक्यं भवति। तत्र प्राप्ताप्राप्तविभाषायाः उदाहरणं भवति विभाषाश्वेः इति, विभाषाश्वेः इति। यद्यपि श्वी इति धातुः वर्तते, श्वी गतिवृद्ध्योः इत्यस्ति, श्वी इति धातुः, श्वी धातोः तत्र लिटि लिटि अर्थात् श्वी धातोः लिटि लिट्लकारे परे, तदा किं करोति, विभाषाश्वेः इत्यनेन सूत्रेण किं करोति, तत्र संप्रसारणं वदति। संप्रसारणं जानन्ति खलु, वचिस्वपि यजादीनां किति इत्यादिषु पाठितं वर्तते। संप्रसारणं भवति इति, इग्गणसंप्रसारणम् इति वक्ति। इग्गणसंप्रसारणम् अर्थात् इकः स्थाने यदि यण् भवति चेत् तदा यण् सन्धिः, यदा तु यणः स्थाने इक् भवति चेत् तदा संप्रसारणम् इति वदन्ति। तथा च इग्गणसंप्रसारणम् इति। तथा च अत्र प्रकृते श्वीधातोः संप्रसारणं भवति लिट्लकारे परे इति वदति। लिट्लकारे परे यदि संप्रसारणं भवति चेत् तत्र इदं सूत्रं प्राप्ताप्राप्तविभाषायाः उदाहरणं। कुतः इत्युक्ते अत्र यद्यपि
ಈ ದ್ವಿತೀಯಾ ವಿಭಕ್ತಿ ಪ್ರತ್ಯಯ ಏವಂ ಬಹು ನೈವ ದ್ವಿವಚನ ಪ್ರತ್ಯಯ ಏವಂ ಬಹುವಚನ ಪ್ರತ್ಯಯಶ್ಚ ಕಿದ್ಭವತಿ ಕಿದ್ಭವತಿ ತತ್ರ ತತ್ರ असंयोगाल् लिट् कित् इति सूत्रेण किद्वद्भावं प्राप्नोति किद्वद्भावम् अर्थात् असंयोगाल् लिट् कित् अर्थात् द्वितीया द्विवचनप्रत्ययः एवं बहुवचनप्रत्ययश्च किद्वद्भावं प्राप्नोति तथा च कित्वात् द्विवचने बहुवचने तावत् वचिस्वपि यजादीनां किति इति सूत्रेण तत्र संप्रसारणं प्राप्तं वर्तते संप्रसारणं प्राप्तं वर्तते परन्तु एकवचने पित्सु पित् वर्तते पित्सु पिच्चकिन्न इति वदन्ति अतः पित्सु किं भवति तत्र संप्रसारणं न भवति तथा च एकवचने संप्रसारणम् अप्राप्तं वर्तते द्विवचने बहुवचने च प्राप्तं वर्तते तथा च प्राप्तस्य सर्वनामसंज्ञायाः प्राप्तस्य संप्रसारणस्य एवं अप्राप्तस्य संप्रसारणस्य च विभाषां करोति इदं सूत्रं तथा च उभयत्रापि संप्रसारणं भवति विकल्पेन इति वक्ति अतः इदं सूत्रं प्राप्ताप्राप्तविभाषा इत्यस्य उदाहरणं भवति प्राप्ताप्राप्तविभाषा नाम तस्यैव नामान्तरं वर्तते उभयत्र विभाषा इत्यपि कथयन्ति तथा च प्राप्ताप्राप्तविभाषा इति परन्तु अत्र कश्चन क्लेशः वर्तते इदानीं यदि लोकप्रसिद्धः विभाषाशब्दस्य विकल्पः इति यदि अर्थं स्वीकुर्मः तर्हि अत्र उभयत्रापि संप्रसारणविकल्पः न सिद्ध्यति इति कथमित्युक्ते तत्र पश्यन्तु तत्र किं भवति इत्युक्ते तत्र यद्यपि इदानीं विभाषा इत्युक्ते लोकप्रसिद्धार्थः विकल्पः इत्यस्ति तथा च सूत्रार्थः एवं सम्पद्यते इदानीं विभाषाश्वेः इत्यस्ति विभाषाश्वेः इत्यस्य अयमर्थः सम्पद्यते इदानीं श्वयतेः विभाषा श्वयतेः संप्रसारणं विभाषा इति श्वयतेः लिटि संप्रसारणं विभाषा इति भवति श्वयतेः लिटि संप्रसारणं विभाषा इत्युक्ते किं भवति इदानीं श्वयतेः लिटि संप्रसारणं विभाषा इत्यस्य तत्र विकल्पः अर्थः यदि इति स्वीकुर्मः तर्हि किं भवति श्वयतेः लिटि संप्रसारणं विभाषा नाम भवति न भवति इत्यर्थः भवति तथा च एवमर्थः यदि एतादृश अर्थं यदि स्वीकुर्मः तर्हि किं स्यात् श्वयतेः लिटि संप्रसारणं भवति न भवति इति सूत्रार्थः सम्पद्यते परन्तु एतादृश सूत्रार्थं यदि स्वीकुर्मः तर्हि किं स्यात् तत्र अर्थात् श्वयतेः लिटि संप्रसारणम् इति भवति न भवति इत्युक्ते तर्हि एकवचने संप्रसारणस्य विकल्पः सिद्ध्यति परन्तु अन्यत्र अर्थात् द्विवचन बहुवचने तावत् संप्रसारणविकल्पः न सिद्ध्यति अपि तु नित्यं संप्रसारणं न स्यादिति स्यात् नित्यं संप्रसारणस्य निषेधः स्यात् तत् कथम् इति चेत् तत्र पश्यन्तु श्वयतेः लिटि संप्रसारणं भवति न भवति इत्यस्ति भवति न भवति इत्युक्ते तत्र प्रथमतः एकवचने संप्रसारणस्य अप्राप्तत्वात् तत्र भवति इत्यंशस्य प्रवृत्तिः भवति एवं न भवति इत्यस्यापि प्रवृत्तिः भवति भवति इत्यस्य एवं न भवति इत्यस्यापि प्रवृत्तिः भवति इति कृत्वा तत्र किं भवति विकल्पः सिद्ध्यति परन्तु यदा तावत् द्विवचने बहुवचने च तत्र यद्यपि वचिस्वपि यजादीनां कित् इति सूत्रेण संप्रसारणं प्राप्तं वर्तते अतः भवति इत्यंशः तत्र प्रवृत्तिं न करोति भवति यतः कुतः तत्र पूर्वमेव भवति इति प्राप्तं वर्तते
तथा च भवति इत्यंशः तत्र प्रवृत्तिं न करोति अपितु केवलं न भवति इत्येव इत्यंशस्यैव तत्र प्रवृत्तिः भवति। तत्र न भवति इत्यस्य न भवति इत्यंशस्यैव प्रवृत्तिः भवति चेत् तत्र किं स्यात्? न भवति इत्यंशस्यैव प्रवृत्तौ तदा नित्यतया संप्रसारणस्य निषेधः स्यात्। नित्यतया संप्रसारणस्य निषेधः। अतः तत्र विकल्पः न सिद्ध्यति इति दोषः आगच्छति। भोः, भवान् तावत् किं कृतवान्? विधिमुखेन व्याख्यानं कृतवान्। विधिमुखेन अर्थात् भवति न भवति इति अयं विधिमुखः। परन्तु वयम् एवं कुर्मः, निषेधमुखेन व्याख्यानं कुर्मः। निषेधमुखं नाम न भवति भवति इति। तथा च इदानीं सूत्रार्थः किं सम्पद्यते? विभाषाश्वेः इत्यस्य तदा श्वयतेः लिटि संप्रसारणं न भवति भवति इति। इदानीं नास्ति दोषः। कुतः? द्विवचने बहुवचने तावत् पूर्वमेव संप्रसारणं प्राप्तं वर्तते। प्राप्तस्य न भवति इत्यनेन निषेधः क्रियते चेत् तदा न भवति इत्यंशस्य प्रवृत्तिः भवति। अनन्तरं भवति इत्यंशस्यापि प्रवृत्तिः भवति। तथा च तत्र विकल्पः सिद्ध्यति खलु इति चेत् तत्र विकल्पः सिद्ध्यति, परन्तु एकवचने तावत् विकल्पः न सिद्ध्यति इति। कुतः इत्युक्ते एकवचने तावत् किं भवति? एकवचने तत्र यद्यपि पूर्वं संप्रसारणम् अप्राप्तं वर्तते प्राक्, तथा च अप्राप्तत्वात् तत्र न भवति इत्यंशस्य प्रवृत्तिः भवति वा? यद्यपि पूर्वमेव न भवति इत्यस्ति, तत्र अप्राप्तं वर्तते, अतः न भवति इत्यंशस्य प्रवृत्तिः न भवति। अपितु केवलं भवति इत्यंशस्यैव प्रवृत्तिः भवति। तथा च केवल भवति इत्यंशस्य प्रवृत्तौ तर्हि किं स्यात्? एकवचने नित्यतया संप्रसारणं स्यात् इत्यापत्तिः स्यात्। तत्र एकवचने नित्यतया संप्रसारणं भवति इति स्यात्। तन्निवारणार्थं किं कर्तुं शक्यते? भोः, वयम् एवं कुर्मः तर्हि एकवचने तावत् विधिमुखेन व्याख्यानं कुर्मः, द्विवचने बहुवचने तावत् निषेधमुखेन कुर्मः। तथा च द्विवचने बहुवचने न भवति भवति इति, एकवचने भवति न भवति इति यदि स्वीकुर्मः तर्हि उभयत्रापि विकल्पः सिद्ध्यति खलु इति चेत्, परन्तु अस्माकं शास्त्रे कश्चन नियमः वर्तते। कः सः नियमः इत्युक्ते, सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति इत्यस्ति। सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति, अर्थात् एकवारं, सकृत् नाम एकवारम् उच्चरितः शब्दः एकमेव अर्थं गमयति। अर्थात् इदानीम् अत्र विभाषाश्वेः इत्यत्र तावत् विभाषा इति एकवारम् एव उच्चारितं पदं वर्तते। तत्पदम् एकमेव अर्थं ज्ञापयति। एकमेव अर्थं नाम एकं विधिमुखेन वा अथवा निषेधमुखेन वा कर्तुं शक्यते। परन्तु भवन्तः किं कुर्वन्तः सन्ति? एकवचने विधिमुखं, द्विवचन बहुवचने निषेधमुखमिति। तथा वक्तुं न शक्यते। कुतः? सकृदुच्चरितन्यायविरोधात्। अतः किं कर्तव्यम्? एकरीत्या व्याख्यानं कर्तव्यं। विधिमुखेन वा कर्तव्यम् अथवा निषेधमुखेन वा कर्तव्यं। परन्तु उभयतापि कर्तुं न शक्यते। उभयतापि कर्तुं न शक्यते इति कृत्वा तत्र विकल्पः एव न सिद्ध्यति उभयत्रापि। एकवचने एवं पित्सु कित्सु च तत्र विकल्पः न सिद्ध्यति इति। अतः तन्निवारणार्थम् उभयत्र संप्रसारणस्य वैकल्पिकसिद्ध्यर्थं किं कर्तव्यं? लोकप्रसिद्धार्थः विकल्पः इत्यर्थः न स्वीकरणीयः, अपितु शब्दशास्त्रे इदानीम् उक्तः खलु निषेधविकल्पयोः विभाषासंज्ञा इति अर्थः स्वीकरणीयः। इदानीं नास्ति दोषः। कुतः इत्युक्ते इदानीं विभाषाश्वेः इति सूत्रस्य अयमर्थः सम्पद्यते, श्वयतेः लिटि संप्रसारणं निषेधः विकल्पः। तथा च निषेधः नाम न भवति इत्यर्थः।
विकल्पः नाम भवति न भवति इति। तथा च सूत्रार्थः श्वयतेः लिटि सम्प्रसारणं न भवति भवति न भवति इत्यर्थः सम्पद्यते। इदानीं नास्ति दोषः, उभयत्रापि सम्प्रसारणस्य वैकल्पिकत्वं सिद्ध्यति। कथमिति चेत् तत्र पश्यन्तु, तत्र प्रथमतः न भवति इत्यंशः वर्तते। न भवति इत्यंशस्य सत्वात् न भवति इत्युक्ते तदानीं पित्सु तत्र एकवचने तावत् सम्प्रसारणम् अप्राप्तं वर्तते। अतः तत्र न भवति इत्यंशस्य प्रवृत्तिः न भवति, मास्तु। अपि तु कित्सु अर्थात् द्विवचने बहुवचने च वचिस्वपि इति सूत्रेण सम्प्रसारणं प्राप्तं वर्तते। तत्र प्राप्तस्य निषेधः क्रियते न भवति इति। तथा च अयमंशः तत्र प्रवृत्तिः भवति। तथा च इदानीं किम् अभवत्, पित्सु पूर्वमेव अप्राप्तं वर्तते, इदानीं न भवति इत्युक्तत्वात् द्विवचने बहुवचने च तत्र प्राप्तस्य निषेधः कृतः वर्तते। इदानीं समस्तं किदकिद्रूपम् एकरूपतां प्राप्तं वर्तते। एकरूपतां सर्वत्रापि इदानीं सम्प्रसारणस्य निषेधः वर्तते। तदा किं भवति, भवति न भवति इति उभयांशस्य प्रवृत्तिः भवति इति कृत्वा तत्र सम्प्रसारणस्य वैकल्पिकत्वं सिद्ध्यति। अतः इदं सूत्रम् आवश्यकम् इत्यर्थः। अर्थात् निषेधविकल्पयोः विभाषासंज्ञा इति वक्तव्यम् इत्यभिप्रायः इति अस्य सूत्रस्य व्याख्यानं भवति। अवगतमिति मन्ये। पुनरेकवारं संक्षेपतया वदामि पुनरेकवारं। तत्र पश्यन्तु, नवा इति विभाषा इत्यस्ति, चतुष्पदात्मकं सूत्रं वर्तते। न वा इति विभाषा इति सूत्रस्य अयमर्थः निषेधविकल्पयोः विभाषासंज्ञा स्यात् इति। परन्तु निषेधविकल्पयोः विभाषासंज्ञा इति कथं वक्तुं शक्यते? कुतः? स्वंरूपं शब्दस्य अशब्दसंज्ञा इति सूत्रेण तत्र किं भवति, शब्दस्य स्वंरूपं संज्ञीभवति। तथा च शब्दस्य स्वंरूपं नाम न वा इति शब्दयोः एव विभाषा संज्ञा स्यात्। कथं तदर्थस्य इति चेत् अत्र इति शब्दस्य ग्रहणं कृतं वर्तते। काकाक्षिन्यायेन उभयत्र उभाभ्यां सम्बध्यते सः शब्दः। तथा च न इति वा इति च, तथा च न इति इत्युक्ते निषेधः इत्यर्थः, वा इति इत्युक्ते विकल्पः इत्यर्थः। तत्कथं लभ्यते इति चेत् स च शब्दः इति शब्दः विपर्यासकृत् अर्थात् वैपरीत्यवाची इति वदामः। कश्चन नियमः वर्तते अस्माकं शास्त्रे। अर्थशास्त्रे इति शब्दग्रहणे शब्दो ग्राह्यः, शब्दशास्त्रे इति शब्दग्रहणे अर्थो ग्राह्यः इत्यस्ति। तथा च प्रकृते अर्थशास्त्रे नाम भाषाशास्त्रे, अस्माकं व्यवहारशास्त्रे इति शब्दस्य ग्रहणं कुर्मः चेत् इदानीं गौः इति वद इति वदामः। गौः इति वद इत्युक्ते अर्थशास्त्रे गौः इति शब्दस्य ग्रहणं भवति। एवम् अर्थशास्त्रे न इति वा इति इत्युक्ते अर्थस्य ग्रहणं भवति। तथा च निषेधविकल्पयोः विभाषासंज्ञा इत्यर्थः सम्पद्यते। इयञ्च विभाषा त्रिविधा वर्तते, प्राप्तविभाषा, अप्राप्तविभाषा, प्राप्ताप्राप्तविभाषा इति। तत्र प्राप्तविभाषायाः उदाहरणं भवति वर्णाश्रमेतरे वर्णाश्रमेतराः इति। यद्यपि इतरशब्दः सर्वादिगणे पठितः, परन्तु तत्र वर्णश्च आश्रमश्च इतरश्च इति यदि द्वन्द्वसमासं कुर्मः तर्हि द्वन्द्वे च इति सूत्रेण तत्र किं भवति, सर्वनामसंज्ञायाः निषेधः भवति। तथा च निषेधः प्राप्तः वर्तते। प्राप्तस्य सर्वनामसंज्ञायाः सर्वनामसंज्ञा निषेधस्य ई विभाषा जसि इति सूत्रं विकल्पं करोति। अतः विभाषां करोति इति कृत्वा प्राप्तविभाषा इत्यस्य उदाहरणं भवति। तथा च वर्णाश्रमेतरे वर्णाश्रमेतराः इति सर्वनामसंज्ञायां सत्याम् इतरे इति, अभावे तु इतराः इति रूपं सिद्ध्यति इति। अप्राप्तविभाषायाः उदाहरणं भवति तीयस्य ङित्सु अर्थात् द्वितीयस्मै द्वितीयाय इति। यद्यपि तीयप्रत्ययः सर्वादिगणे न पठितः, सर्वादिगणे पाठाभावात् तस्य सर्वनामसंज्ञा नास्ति,
परन्तु तीयस्य ङित्सु वा इति वार्तिकः वर्तते। तथा च वार्तिकेन ङित् प्रत्यये परे ङिद्भूतप्रत्ययानां परे प्रत्ययेषु परेषु तदा किं भवति सर्वनामसंज्ञा विकल्पः भवति इति। तथा च अप्राप्तस्य सर्वनामसंज्ञा अप्राप्तायाः सर्वनामसंज्ञायाः तत्र विभाषां करोति इदं वार्तिकम् इति कृत्वा अप्राप्तसर्वनामसंज्ञायाः दृष्टान्तः अयं भवति इति। तथा एवं प्राप्ताप्राप्तविभाषा इत्यस्य उदाहरणं भवति विभाषाश्वेः इति। यद्यपि विभाषाश्वेः इति सूत्रेण श्वीधातोः लिटि सम्प्रसारणं विभाषा इति वदति, परन्तु लोकप्रसिद्धार्थः यदि वयं स्वीकुर्मः अत्र लोकप्रसिद्धार्थः विकल्पः इत्यर्थः स्वीकुर्मः तर्हि उभयत्र अर्थात् एकवचने द्विवचनबहुवचनेषु च विकल्पः न सिद्ध्यति इत्यर्थः। तत् कथम् इत्युक्ते भोः पश्यन्तु, इदानीं सूत्रार्थः किं भवति विभाषाश्वेः इत्युक्ते श्वयतेः लिटि सम्प्रसारणं भवति न भवति इत्यर्थः भवति। तदा एकवचने अप्राप्तत्वात् सम्प्रसारणस्य द्विवचने बहुवचने च प्राप्तत्वात् तत्र एकवचने विकल्पः सिद्ध्यति, परन्तु द्विवचनबहुवचनेषु तत्र प्राप्तत्वात् भवति इत्यंशस्य प्रवृत्तिः न भवति, केवलं न भवति इत्यंशस्य प्रवृत्तिः स्यात्। तदा किं भवति तत्र नित्यं सम्प्रसारणनिषेधः स्यात् इत्यापत्तिः। अतः तन्निवारणार्थं भोः तत्र विधिमुखेन व्याख्यानं कृतं वर्तते, निषेधमुखेन कुर्मः खलु न भवति भवति इति कर्तुं शक्यते खलु इति चेत् यदि एवं कुर्मः तर्हि किं स्यात् श्वयतेः सम्प्रसारणं लिटि सम्प्रसारणं न भवति भवति इति। तदा तावत् द्विवचने बहुवचने च विकल्पः सिद्ध्यति। कुतः तत्र प्राप्तत्वात् न भवति इत्यंशस्य प्रवृत्तिः भवति, एवं भवति इत्यंशस्यापि प्रवृत्तिः भवति, परन्तु एकवचने तावत् तथा न भवति। कुतः तत्र अप्राप्तत्वात् पूर्वमेव न भवति इत्यंशस्य प्रवृत्तिः न भवति, केवलं भवति इत्यंशस्य प्रवृत्तिः भवति। अतः तत्र नित्यतया सम्प्रसारणं प्राप्तं स्यात्। तन्निवारणार्थं तत्र निषेधमुखेनापि व्याख्यानं कर्तुं न शक्यते। भोः एकत्र एकवचने तावत् विधिमुखेन द्विवचनबहुवचनेषु च निषेधमुखेन व्याख्यानं कर्तुं शक्यते खलु इति चेत् तथापि वक्तुं न शक्यते। कुतः सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति इति नियमः वर्तते। सकृदुच्चरितन्यायविरोधः स्यात्। अतः एकवारम् उच्चारितः शब्दः एकमेव अर्थात् विधिमुखेन वा अथवा निषेधमुखेन वा तत्र व्याख्यानं कर्तुं शक्यते, उभयतापि कर्तुं न शक्यते। अतः किं कर्तव्यम् इत्युक्ते अतः व्याकरणरीत्या निषेधविकल्पयोः विभाषासंज्ञा इति वक्तव्यम्। इदानीं नास्ति दोषः। कुतः इदानीं सूत्रार्थः किं भवति निषेधविकल्पयोः विभाषा इत्युक्तत्वात् श्वयतेः लिटि सम्प्रसारणं न भवति भवति न भवति इति भवति। तथा च इदानीं तत्र एकवचने अप्राप्तत्वात् सम्प्रसारणस्य न भवति इत्यंशस्य प्रवृत्तिः न भवति मास्तु, परन्तु द्विवचने बहुवचने च प्राप्तत्वात् न भवति इत्यंशस्य प्रवृत्तिः भवति, तदा तत्र निषेधः भवति। इदानीं समस्तं किदकिद्रूपम् एकरूपं सञ्जातम्। इदानीम् उभयत्रापि भवति इत्यंशस्य न भवति इत्यंशस्य प्रवृत्तिः भवति इति कृत्वा तत्र सम्प्रसारणवैकल्पिकत्वं सिद्ध्यति इति अभिप्रायः। अतः उभयत्र विभाषार्थम् इदं सूत्रम् आवश्यकम् इत्यर्थः। अवगतं वा? किञ्चित् दीर्घव्याख्यानं वर्तते, सुष्ठु सम्यक् श्रुत्वा सम्यक् चिन्तनं कृत्वा वदन्तु। भवतु। व्यासाय भवनाशाय हरे नमः।